वासुदेवाय शङ्क्षणं प्रद्युम्नाय नमः, अनिरुद्धाय नमः, पुरोहितमामरविशुभाय नृसिंहाय नमः, अच्युताय नमः, जनार्दनाय नमः, उपेन्द्राय नमः, हराय नमः, कृष्णाय नमः, ॐ केशवाय नमः, ॐ नारायणाय नमः, माधवाय नमः, गोविन्दाय नमः, विष्णवे नमः, ॐ मधुसूदनं विष्णुं वामनसीदाराय नमः, ऋषिकेशाय नमः, पद्मार्भाय नमः, दामोदराय नमः, वासुदेवं शङ्क्षणं प्रद्युम्नाय नमः, अनिरुद्धाय नमः, पुरोहितमरवक्षुभाय नृसिंहाय नमः, अच्युताय नमः, जनार्दनाय नमः, उपेन्द्राय नमः, हराय नमः, कृष्णाय नमः, ॐ तद्विष्णो परमं पदगं सदा वसन्ति श्रीदेव चक्षुरारम् तद्विप्रासोऽन्यवो जाग्रवंशस्मिन्निरे विष्णु यत्परमं परम्। गुरु ब्रह्मा गुरु विष्णु गुरुदेवो महेश्वरं गुरु शिक्षा परं ब्रह्म तस्मै श्रीगुरुवे नमः। श्रीराधकृष्णस्मारम्भं कृष्णचैतन्यमार्यमं श्रीरमदार्भायन्तं वन्दे गुरु परम्परं यस्य देवनिर्मत्यार्य भरीषिता परिषदं विज्ञान।